ओम श्रीगुरुभ्यो नमः। हरिः ओम्। प्राक्कक्षायां षोडशिग्रहणे धर्मलक्षणस्य अधर्मलक्षणस्य अतिव्याप्तिर्नास्ति इत्यंशः व्याख्यानसहिततया दृष्टः आसीत्। तत्र इदानीम् अनुमानप्रक्रिया उच्यते। एवञ्च विधिवाक्ये निषेधवाक्ये च प्रत्येकम् अनुमानद्वयं फलति। तत्र एवं स्थितिरासीत्। विधिना निषेधेन च इतराङ्गैरेव क्रतुमहोपकारसिद्ध्यति तावन्मात्रस्य आक्षेपः क्रियते इत्युक्तम्। विधिना च फलाधिक्याक्षेपः क्रियते इत्यादिकम् उक्तम्। अतः एतत्सम्बन्धित्वेन अत्र अनुमानचतुष्टयं निरूप्यते। षोडशिग्रहणम् अतिरात्र उपकारजनकं प्रवर्तनाविषयत्वात् इति प्रथममनुमानम्। प्रथमतः निषेधस्य प्रवृत्तिर्वक्तुं न शक्यते। तो हि निषेधस्य प्राप्तिसापेक्षत्वम् इति नियमः अस्ति। अतः निषेध्यः यः पदार्थः तस्य प्रमाणान्तरेण प्राप्तिः प्रथमतः सम्भावनीया। तदुत्तरकाले निषेधस्य प्रवृत्तिः वक्तुं शक्यते। प्रकृते इदानीं नातिरात्रे षोडशिनं गृह्णाति इत्यत्र निषेध्यमस्ति षोडशिग्रहणम्। तस्य प्राप्तिः विधिना भवति। विधिश्च अतिरात्रे षोडशिनं गृह्णाति इति विधिः। अतः विधिना प्रथमतः किम् आक्षिप्यते तद् वक्तव्यम्। अतः तदुक्तं षोडशिग्रहणम् अतिरात्रोपकारजनकं प्रवर्तनाविषयत्वात् इति प्रथमं। षोडशिग्रहणं पक्षीकृत्य तत्र अतिरात्र उपकारजनकत्वं साध्यते। प्रवर्तनाविषयत्वं हेतुः। प्रवर्तनाविषयत्वं विजातीयप्रवर्तनाविषयत्वम् अयम् अतिरात्रे प्रवर्तताम् इत्याकारक प्रवर्तनाविषयत्वम्। प्रवर्तनायाः विषयः सङ्कोचनीयः अस्ति इति कृत्वैव साध्ये अतिरात्रस्य भानं वक्तुं शक्यते। अतः षोडशिग्रहणे अतिरात्र उपकारजनक अतिरात्रे षोडशिनं गृह्णाति इत्यस्ति। तस्मात् अतिरात्रे इदम् उपकारं जनयति। षोडशिग्रहणम् उपकारं जनयति इति प्रथमतः विधिवाक्यानुरोधेन उन्नीयते। विधिवाक्येन अर्थः प्रमितश्चेत् नातिरात्रे षोडशिनं गृह्णाति इति निषेधः इदानीं स्वार्थबोधने समर्थः भवति। अतः द्वितीयम् अनुमानं निषेधानुरोधेन उच्यते। षोडशिग्रहणं फलबाहुल्यजनक उपकारजनकम् अभ्युनुज्ञाविधिविषयभिन्नत्वे सति निषेध्यत्वसमानाधिकरणविधेयत्वात्। पुनः तदेव षोडशिग्रहणं पक्षीकृत्य फलबाहुल्यजनक उपकारजनकम् अधिकफलसम्पादकः यः उपकारः तादृश उपकारस्य जनकमस्ति। पूर्वम् अतिरात्र उपकारजनकमित्यनुमितमासीत्। इदानीं कीदृश अतिरात्रोपकारकत्वम् इति चेत् फलबाहुल्यजनकः यः उपकारः अतिरात्रजनकमिति न अतिरात्र उपकारजनकं स च उपकारः कीदृशः फलबाहुल्यजनकः यः उपकारः तज्जनकम् इत्यनुमीयते। किमर्थम् अभ्युनुज्ञाविधिविषयभिन्नत्वे सति निषेध्यत्वसमानाधिकरणविधेयत्वात्। यस्मात् अत्र निषेधः अस्ति। अभ्युनुज्ञाविधेः अयं विषयः न भवति। पुनः निषेधोऽपि वर्तते। अतः निषेध्यत्वसमानाधिकरणविधेयत्वम्। तत्र निषेध्यत्वसमानाधिकरणविधेयत्वम् अतिरात्रे षोडशिनं गृह्णाति इत्यनेन विधेयत्वमस्ति। नातिरात्रे षोडशिनं गृह्णाति इत्यनेन निषेधोऽपि वर्तते। अतः निषेध्यत्वसमानाधिकरणविधेयत्वं षोडशिग्रहणे अस्ति। एवञ्च अभ्युनुज्ञाविधिविषयभिन्नत्वमपि अस्ति। अतिरात्रे षोडशिनं गृह्णाति इति अयं विधिः न अभ्युनुज्ञाविधिः अस्ति। तस्मात् अभ्युनुज्ञाविधिविषयभिन्नत्वमपि अस्ति इति तादृश अभ्युनुज्ञाविधिविषयभिन्नत्वमप्यस्ति निषेध्यत्वसमानाधिकरणविधेयत्वमप्यस्ति इति कृत्वा अत्र फलबाहुल्यजनक उपकारजनकत्वम् अनुमीयते।
मया आदौ उक्तं द्वितीय अनुमानं निषेधानुरोधेन अस्ति इति। निषेधानुरोधेन इति न, निषेधोत्तरकाले पुनः विध्यनुरोधेन फलाधिक्यं यदाक्षिप्यते तदनुरोधेन। इदम् अनुमानद्वयमपि विधिसम्बन्धित्वेनैव अस्ति। निषेध उत्तरकाले पुनः यदा विधिः अर्थान्तरम् आक्षिपति, फलबाहुल्यादिकम् आक्षिपति, तत्सम्बन्धि इदमनुमानमस्ति। अत्र हेतौ अभ्युनुज्ञाविधिविषयभिन्नत्वे सति निषेध्यत्वसमानाधिकरणविधेयत्वादिति दलद्वयमस्ति। किमर्थं दलद्वयम् इति चेत् केवलम् तत्र निषेध्यत्वसमानाधिकरणविधेयत्वम् एव इति हेतुरुच्यते, तर्हि अभ्युनुज्ञाविधिविषये अनृतवदनादौ अपि फलबाहुल्यजनक उपकारजनकत्वस्य अनुमानं स्यात्, तथा तु नेष्यते। तत्र पूर्वप्रमित अनिष्टसाधनत्वस्य अभावमात्रम् आक्षिप्यते। तस्मात् निषेध्यत्वसमानाधिकरणविधेयत्वमात्रोक्तौ व्यभिचारः भवति। विवाहार्थ अनृतवदनादौ व्यभिचारः भवति। अतः अभ्युनुज्ञाविधिविषयभिन्नत्वमिति दीयते। तत्र अभ्युनुज्ञाविधिविषयत्वमेव अस्ति अनृतवदनादौ, अभ्युनुज्ञाविधिविषयभिन्नत्वं नास्ति इति कृत्वा व्यभिचारः वारयितुं शक्यते। साध्यं तत्र नास्ति। निषेध्यत्वसमानाधिकरणविधेयत्वम् आसीदित्येवं व्यभिचारः प्रसक्तः, सः वारयितुं शक्यते अभ्युनुज्ञाविधिविषयभिन्नत्वमिति प्रथमेन दलेन। अस्तु, तर्हि अभ्युनुज्ञाविधिविषयभिन्नत्वमिति भवतु इत्येव भवतु इति चेत् फलबाहुल्यजनक उपकारजनकत्व अभावाधिकरणं भवति। शुद्धसमिद्धादियागः उदासीनः घटादिर्वा, तत्र अभ्युनुज्ञाविधिविषयभिन्नत्वमस्ति। उदासीने घटादौ समिद्यागादिषु, क्रत्वङ्गभूतसमिद्यागादिषु फलबाहुल्यजनक उपकारजनकत्वं नास्ति। उपकारजनकत्वमस्ति, फलबाहुल्यजनकत्वविशिष्टः यः उपकारः तज्जनकत्वं समिद्यागादिषु क्रत्वर्थभूतेषु समिद्यागादिषु उदासीनेषु घटेषु च वर्तते। तत्र अभ्युनुज्ञाविधिविषयभिन्नत्वमस्ति इति कृत्वा पुनः व्यभिचारः। अतस्तद्वारणार्थं निषेध्यत्वसमानाधिकरणविधेयत्वमिति दीयते। समिद्यागे विधेयत्वमस्ति चेदपि निषेध्यत्वसमानाधिकरणविधेयत्वं नास्ति। घटादौ विधेयत्वमेव नास्ति। अतः उदासीनघटादिवारणार्थं विधेयत्वमिति दलं, समिद्यागस्य पुनः अतिव्याप्तिवारणार्थं निषेध्यत्वसामानाधिकरण्यं विधेयत्वे विशेषणम्। अतः निषेध्यत्वसमानाधिकरणविधेयत्वम् इति दीयते चेत् समिद्यागादिषु उदासीनघटादिषु च अतिव्याप्तिः, व्यभिचारः, अतिव्याप्तिर्न व्यभिचारः वारयितुं शक्यते इत्येवम्। अतः अत्र दलद्वयं दत्तम्। निषेधानुरोधेन पुनः अनुमानद्वयं भवति। तत्र प्रथमतः निषेधानुरोधेन प्रथममनुमानं षोडशिग्रहणम् अतिरात्र अनुपकारकं निवर्तनाविषयत्वात्। अत्र नातिरात्रे षोडशिनं गृह्णाति इति निषेधः यः वर्तते, निवर्तना या वर्तते, तद्विषयत्वमस्ति इति कृत्वा अतिरात्र अनुपकारकत्वं साध्यते। अतिरात्रे अस्य अपेक्षा नास्ति इत्येवम्। यतोहि निषेधविषयत्वमस्ति इति कृत्वा तदुत्तरकाले पुनः अतिरात्र अपूर्वसाधनीभूतषोडशिग्रहणजन्य उपकारः षोडशिग्रहणभिन्न इतराङ्गजन्यः षोडशिग्रहण अजन्यत्वे सति प्रधानोपकारत्वात्। इदानीं तावत् उपकारं पक्षीकृत्य साध्यते। अतिरात्र अपूर्वसाधनीभूत षोडशिग्रहणजन्य उपकारः, अत्र अतिरात्र अनुपकारकत्वमित्युक्तं, परन्तु पूर्वम् अतिरात्र उपकारजनकत्वम् इति कश्चन उपकारस्तु तेन जायते इति तु साधितं। सः यः उपकारः, षोडशिग्रहणेन जायमानः यः उपकारः, सः षोडशिग्रहणभिन्न इतराङ्गजन्यः इत्येवं। नाम अतिरात्र अपूर्वसाधनीभूतः यः उपकारः, तत्र षोडशिग्रहणजन्यः इति उपलक्षणम्। अतिरात्र अपूर्वसाधनीभूतः यः उपकारः, सः षोडशिग्रहणभिन्न इतराङ्गेन इव
उत्पत्तुं योग्यते। अतः षोडशिग्रहणातिरिक्त अङ्गजन्यः षोडशिग्रहणस्य तत्र अपेक्षा नास्ति इति द्योत्यते। अतः षोडशिग्रहणभिन्न इतराङ्गजन्यः षोडशिग्रहण अजन्यत्वे सति प्रधानोपकारत्वात्। अयं यः उपकारः षोडशिग्रहण अजन्यः इदं तु पूर्वं साधितम् अतिरात्र अनुपकारकत्वमित्येवम्। अतः षोडशिग्रहण अजन्यत्वे सति प्रधानोपकारत्वात् इति। अतः षोडशिग्रहणेन न जायते, परन्तु अयं प्रधानोपकारः अस्ति, तस्मात् इतराङ्गेन जायते इत्येवम् उन्नयनमत्र क्रियते। अतः षोडशिग्रहण अजन्यत्वे सति प्रधानोपकारत्वात् इत्येवं हेतुः अत्र निर्दिष्टः अस्ति। अत्रापि दलद्वयमस्ति। षोडशिग्रहण अजन्यत्वम् इति एकः हेतुः, प्रधानोपकारत्वम् इत्यपरः हेतुः। यदि प्रधानोपकारत्वम् इत्येव तत्र हेतुः निर्दिश्यते, तर्हि षोडशिग्रहणभिन्न इतराङ्गजन्यत्वं साध्यं। षोडशिग्रहणभिन्न इतराङ्गजन्यत्वाभावाधिकरणे नाम षोडशि ग्रहणेन यः उपकारः जायते, नाम फलबाहुल्यजनकः यः उपकारः, अतः षोडशिग्रहणभिन्न इतराङ्गेण इतराङ्गजन्यत्वं नास्ति। तादृशजन्यत्वाभावाधिकरणे प्रधानोपकारत्वं तु अस्ति इति कृत्वा, नाम फलबाहुल्यजनक उपकार इत्यादि फलबाहुल्यजनकः यः उपकारः सः प्रधानोपकारः एव। तादृश उपकारे षोडशिग्रहणभिन्न इतराङ्गजन्यत्वं नास्ति। नाम अग्रे कल्प्यमानं यत् फलबाहुल्यजनक उपकारः, तस्मिन् उपकारे षोडशिग्रहणभिन्न इतराङ्गजन्यत्वं नास्ति। यतोहि षोडशिग्रहणेन तु जायते, षोडशिग्रहणभिन्न अन्येन अङ्गेन जायते इति नास्ति। तत् षोडशिग्रहणस्यैव इदमस्ति। अतः तादृशफलबाहुल्यजनकत्वविशिष्टः यः उपकारः तत्र प्रधानोपकारत्वमस्ति, षोडशिग्रहणभिन्न इतराङ्गजन्यत्वं नास्ति इति व्यभिचारः। अतः किं देयं? षोडशिग्रहण अजन्यत्वमिति देयं। फलबाहुल्यजनकत्वविशिष्टः यः उपकारः सः षोडशिग्रहणजन्यः एव अस्ति, षोडशिग्रहण अजन्यो नास्ति इति कृत्वा व्यभिचारः वारयितुं शक्यते। अस्तु, तर्हि षोडशिग्रहण अजन्यत्वमित्येव दलं भवतु इति चेत्, तथा यदि निरूपणं क्रियते, तर्हि षोडशिग्रहणभिन्न इतराङ्ग अजन्यत्वम् इतराङ्गजन्यत्वं साध्यम्। इतराङ्गजन्यत्वाभावः घटादावप्यस्ति। तर्हि तत्र षोडशिग्रहणभिन्न इतराणि अङ्गानि दीक्षिणीयप्रायणीयादीन्यङ्गानि तदजन्यत्वं घटस्य अस्ति। घटस्य कपालादिजन्यत्वमस्ति, दीक्षिणीयप्रायणीय षोडशिग्रहणभिन्नानि यान्यङ्गानि तज्जन्यत्वं नास्ति। भिन्नानि इतराङ्गमित्यनेन पदेन तत्र प्रायणीयादिकमेव तत्र स्वीक्रियते। अतः साध्याभावाधिकरणं भवति घटादिकं। तत्र षोडशिग्रहण अजन्यत्वमस्ति। यतोहि घटः षोडशिग्रहणेन न जायते इति, तस्मात् साध्याभावाधिकरणे घटे षोडशिग्रहण अजन्यत्वरूपं दलमस्ति इति कृत्वा पुनः व्यभिचारः स्यात्। अतस्तद्वारणार्थं प्रधानोपकारत्वम् इति देयं। तत्र तु प्रधानोपकारत्वं नास्ति, घटादीनां प्रधानोपकारत्वं नास्ति इति कृत्वा व्यभिचारः वारयितुं शक्यते इत्येवम् अतिरात्र अपूर्वसाधनीभूतम् उपकारं पक्षीकृत्य षोडशिग्रहणभिन्न इतराङ्गजन्यत्वं साध्यते, षोडशिग्रहण अजन्यत्वे सति प्रधानोपकारत्वम् इति अनेन हेतुना। इत्येवं निषेधस्थले अनुमानद्वयं भवति, विधिस्थले अनुमानद्वयं भवति इत्यंशः अत्र दर्शितः। स्पष्टञ्च इदं चतुर्थे शम्भुभट्टस्य प्रभावलीग्रन्थे। इमान्यनुमानानि शम्भुभट्टकृतप्रभावलीग्रन्थे, भाट्टदीपिकाव्याख्यानात्मके प्रभावलीग्रन्थे चतुर्थाध्याये इमान्यनुमानानि उपलभ्यन्ते इत्येवम्। अतः इदम् अनुमानं प्रभावलीतः उद्धृतमस्ति इत्येवमर्थः। एतच्च नैघटितविधिवाक्यार्थविचार अवसरे विस्तरेण निरूपयिष्यामः।
पुनः नैघटितविधिवाक्यार्थविचारः विधिवादे अन्ते अस्ति। इदानीं तु धर्मलक्षणविचारः जायमानः अस्ति। द्वितीयं प्रकरणं विधिवादः। तत्र अन्ते निषेधस्थले कथं वाक्यार्थः इत्येवं विचार्यते। तत्काले तु विस्तारेण अस्य अंशस्य निरूपणं भविष्यति। अतः उक्तं नैघटितविधिवाक्यार्थविचारावसरे विस्तरेण निरूपयिष्यामः। अतः तत्र अनिष्टसाधनत्व अनाक्षेपात् अतस्तत्रापि न अधर्मत्वापत्तिः इति अतः इत्यस्ति। अतः इत्यस्य कः अर्थः इति चेत् तत्र अनिष्टसाधनत्व अनाक्षेपात्, तत्र नाम षोडशिग्रहणे अनिष्टसाधनत्वस्य आक्षेपः यस्मान्नास्ति तस्मात् तत्रापि न अधर्मत्वापत्तिः। तत्र न अधर्मत्वापत्तिरिति निषेध्यत्वेपि न अधर्मत्वापत्तिरित्यर्थः। यद्यपि निषेधः विषयीकरोति षोडशिग्रहणं, तथापि तत्र अधर्मत्वमिति नास्ति, यतोहि तत्र अनिष्टसाधनत्वाक्षेपः इति नास्ति। तस्मात् इत्येवमर्थः अत्र उक्तः। एवम् अतिव्याप्तेः पूर्वं या अतिव्याप्तिश्शङ्किता सा इदानीं वारिता भवति इत्येवम्। तदुत्तरकाले वेदबोधित इष्टसाधनताकत्वं धर्मस्य लक्षणं, वेदबोधित अनिष्टसाधनताकत्वम् अधर्मस्य लक्षणम् इत्युक्तम्। तत्र वेदबोध्यत्वं किं रूपम् इत्येवम् अत्र विशेषतः विचार्यते। अयं विचारः किमर्थमिति अग्रे तेन इत्यनेन स्वयं ग्रन्थकारः वदति। वेदबोध्यत्वञ्च वेदातिरिक्तप्रमाणेन स्वातन्त्र्येण अबोध्यत्वे सति वेदबोध्यत्वम्। वेदबोध्यत्वस्य परिष्कारः क्रियते। वेदमात्रबोध्यत्वम् इत्येवम् अर्थः। तत्रापि कः अर्थः? वेदातिरिक्तानि यानि प्रमाणानि, प्रत्यक्षादीनि प्रमाणानि, तादृशप्रत्यक्षमित्युपलक्षणम्, अन्यानि यानि प्रमाणानि तादृशप्रमाणेन स्वातन्त्र्येण अबोध्यत्वं, स्वतन्त्रतः यदिष्टसाधनत्वं ज्ञातुं न शक्यते, परन्तु वेदेन तु ज्ञातुं शक्यते इत्येवम् इदानीं लक्षणं सञ्जातम्। वेदातिरिक्तप्रमाणेन स्वातन्त्र्येण यद् न गृह्यते यदिष्टसाधनत्वं, वेदातिरिक्तप्रमाणेन स्वतन्त्रतया ज्ञातुं न शक्यते। वेदमूलकते स्वातन्त्र्येण इत्यस्य कः अर्थः? तत् स्वतन्त्रतया इष्टसाधनत्वं, यादृशम् इष्टसाधनत्वं न बुध्यते, परन्तु वेदमूलकतया इतरप्रमाणेनापि ज्ञातुं शक्यते, अतः स्वातन्त्र्येण इति शब्दः। परन्तु वेदेन तु तादृश इष्टसाधनत्वं ज्ञातुं शक्यते इति वेदबोध्यत्वम्। अतः वेदातिरिक्तप्रमाणेन स्वातन्त्र्येण अगृह्यत्वे सति वेदेन गृह्यत्वम् इति यस्य वर्तते, वेदेन गृह्यमाणत्वं यस्य इष्टसाधनत्वस्य अस्ति, तादृश इष्टसाधनतावत्वं धर्मस्य लक्षणम्। इदञ्च ज्योतिष्टोमादिषु वक्तुं शक्यते। ज्योतिष्टोमस्य स्वर्गसाधनत्वं वेदातिरिक्तप्रमाणेन प्रत्यक्ष अनुमान अर्थापत्त्यादिना स्वातन्त्र्येण ज्ञातुं न शक्यते। स्वातन्त्र्येण तादृशमिष्टसाधनत्वं वेदातिरिक्तप्रमाणेन ज्ञातुं न शक्यते, वेदेन तु ज्ञातुं शक्यते इति कृत्वा स्वातन्त्र्येण अबोध्यत्वे सति वेदबोध्यत्वं ज्योतिष्टोमीय इष्टसाधनत्वे अस्ति इति कृत्वा तादृश इष्टसाधनतावत्वात् ज्योतिष्टोमस्य एतत् अस्ति, धर्मत्वम् अङ्गीकर्तुं शक्यते इत्येवम्। एवं परिष्कारः किमर्थं क्रियते? वेदातिरिक्तप्रमाणेन इत्यादि परिष्कारस्य का अपेक्षा अस्ति इत्येवम् अग्रे निरूप्यते। तेन तत्त्वसाक्षात्काररूपब्रह्मज्ञानस्य ब्रह्मविषयकसविलास अज्ञाननिवृत्तिरूपमोक्षजनकत्वस्य प्रमाणान्तरसिद्धस्य उपनिषद्बोध्यत्वेपि न तस्य धर्मत्वापत्तिः। एतादृशपरिष्कारस्य प्रयोजनं निरूप्यते। इदानीं ब्रह्मज्ञानमस्ति, ब्रह्मज्ञानस्य मोक्षजनकत्वं प्रमाणान्तरेण अवधारितमस्ति। नान्यः पन्था विद्यते जनाय इत्येवं रीत्या तरति शोकमात्मवित् इत्येवं रीत्या ब्रह्मज्ञानस्य मोक्षजनकत्वं वेदेन अवधारितमस्ति। अत्र इदानीं वेदेन अवधारितं लोकतः अप्यवधारितमिति अग्रे वक्तव्यं। तत्र तादृशमोक्षः यः अस्ति, इष्टभूतः यः मोक्षः अस्ति,
तज्जनकत्वं मोक्षजनकत्वं ब्रह्मज्ञानस्य वेदानुरोधेन सामान्यत अवधारितमस्ति इति कृत्वा ब्रह्मज्ञानस्य धर्मलक्षणस्य ब्रह्मज्ञाने धर्मलक्षणस्य अतिव्याप्तिः स्यात्। इष्टसाधनत्वं मोक्षरूपं यदिष्टं तत्साधनत्वं ब्रह्मज्ञाने वेदेन बोधितमस्ति इति कृत्वा वेदबोधित इष्टसाधनत्वं ब्रह्मज्ञानस्य अस्ति इति कृत्वा ब्रह्मज्ञानस्य किं स्यात् धर्मलक्षणस्य अतिव्याप्तिः स्यात् ब्रह्मलक्षणे ब्रह्मज्ञाने ब्रह्मलक्षणेन ब्रह्मज्ञाने धर्मलक्षणस्य अतिव्याप्तिः स्यात्। तदेव अत्र उक्तं तत्त्वसाक्षात्काररूपं यद् ब्रह्मज्ञानम् आत्मनः तत्त्वेन साक्षात्कारः यः वर्तते इदमेव ब्रह्मज्ञानमित्युच्यते। तादृशब्रह्मज्ञानस्य मोक्षजनकत्वमस्ति। मोक्षश्च कीदृग्रूपः इत्येवम् उक्तं ब्रह्मविषयकसविलास अज्ञाननिवृत्तिरूपः मोक्षः अस्ति। ब्रह्मविषयकम् अज्ञानं यत्किञ्चिदज्ञानमिति न घटाद्यज्ञानमिति न अपि तु ब्रह्मविषयकम् अज्ञानमस्ति। तच्च अज्ञानं कीदृशं सविलास अज्ञानरूपमस्ति। सविलासः तादृश विलाससहित अज्ञानं वर्तते इति तादृश अज्ञानस्य निवृत्तिः तत्र विलासमित्यनेन जगदादिसम्बन्धः कर्तुं शक्यते। तादृश अज्ञानमस्ति तादृश अज्ञानस्य निवृत्तिरूपः मोक्षः। तज्जनकत्वं ब्रह्मज्ञानस्य वर्तते इति कृत्वा अतिव्याप्तिः स्यात्। वेदबोधित इष्टसाधनत्वमित्युच्यते चेत् अतिव्याप्तिः स्यात्। परन्तु इदानीं यः परिष्कारः कृतः वेदातिरिक्तप्रमाणेन स्वातन्त्र्येण अबोध्यत्वे सति वेदबोध्यत्वमिति यः परिष्कारः कृतः तथा सति अतिव्याप्तिर्नास्ति इति निरूप्यते। कथं प्रमाणान्तरसिद्धस्य उपनिषद्बोध्यत्वेपि न तस्य धर्मत्वापत्तिः। अयमंशः प्रमाणान्तरेणैव सिद्धः अस्ति। कथम् अज्ञानस्य निवृत्तिः ज्ञानेन भवति इति तु अनुमानेनैव साधयितुं शक्यते। अर्थापत्या वा साधयितुं शक्यते। यद्विषयकमज्ञानं यद्वर्तते तद्विषयकज्ञानेन निवर्तते। घटविषयकम् अज्ञानमस्ति चेत् घटविषयकज्ञानेन तन्निवर्तते इत्ययमंशः लोकतः एव अवधारितः अस्ति। अन्वयव्यतिरेकाभ्याम् अवधारितः अस्ति। तर्हि सामान्यमुखी काचन व्याप्तिरुक्ता भवति। तद्विषयक अज्ञाननिवृत्तिः तद्विषयकम् अज्ञानं तद्विषयकज्ञाननिवर्त्यम् इत्येवम्। अथवा तद्विषयक अज्ञानस्य निवृत्तिः तद्विषयकज्ञानप्रयुक्ता ज्ञानजन्या इत्येवं काचन सामान्यमुखी व्याप्तिः अत्र उद्भावयितुं शक्यते। तयैव सामान्यमुख्या व्याप्त्या इष्टसाधनत्वं तादृशनिवृत्तिसाधनत्वम् अवधारितमस्ति। तर्हि अत्र ब्रह्मविषयक अज्ञानस्य निवृत्तिर् अपेक्षते चेत् ब्रह्मविषयकज्ञानम् अपेक्षते इत्येवं रूपेण अर्थः सामान्यमुख्यैव सिद्धः अस्ति इति। तादृश इष्टसाधनत्वं वेदाति अतिरिक्तप्रमाणेन सामान्यमुख्यव्याप्त्यादिना अनुमानेन अर्थापत्या वा स्वातन्त्र्येण बोध्यत्वमेव इष्टसाधनत्वे अस्ति। अबोध्यत्वम् इति नास्ति इष्टसाधनत्वे। ब्रह्मज्ञानीय इष्टसाधनत्वे वेदातिरिक्तप्रमाणेन स्वातन्त्र्येण बोध्यत्वमेव अस्ति, अबोध्यत्वं नास्ति इति कृत्वा विशिष्टम् इष्टसाधनत्वं ब्रह्मज्ञाने नास्ति इति ब्रह्मज्ञाने धर्मलक्षणस्य अतिव्याप्तिः वारयितुं शक्यते इत्येवम्। अतः प्रमाणान्तरसिद्धस्य उपनिषद्बोध्यत्वेपि प्रमाणान्तरेण सिद्धिरस्ति इत्यनेन वेदातिरिक्तप्रमाणेन स्वातन्त्र्येण बोध्यत्वमस्ति। उपनिषद्बोध्यत्वेपि इत्यनेन वेदबोध्यत्वमपि अस्ति। वेदबोध्यत्वमस्ति चेदपि वेदातिरिक्तप्रमाणेन स्वातन्त्र्येण बोध्यत्वमेव अस्ति, अबोध्यत्वं नास्ति इत्येतदर्थं तथा निरूपणमत्र कृतमस्ति इति न तस्य धर्मत्वापत्तिः। यदापि प्रपञ्चस्य सत्यत्वेन न ज्ञानकार्यत्वम्। इदानीं तत्र मोक्षः वेदान्तमतानुरोधेन अज्ञाननिवृत्तिरूपः, नैयायिकमतानुरोधेन तु एकविंशतिदुःखध्वंसरूपः इत्येवम्। तर्हि
वेदान्तमतानुरोधेन अज्ञाननिवृत्तिरूपः मोक्षः इति यदि स्वीक्रियते तर्हि अयमंशः सामान्यमुख्याव्याप्त्य अनुमानेनैव सिद्धः इति वक्तुं शक्यते। परन्तु यदा नैयायिकमतानुरोधेन एकविंशतिदुःखध्वंसरूपः मोक्षः इति यदि स्वीक्रियते तत्काले तु अयमंशः प्रमाणान्तरेण सिद्धः इति वक्तुं न शक्यते। तर्हि तत्काले तत्र अतिव्याप्तेः वारणं कथं कर्तव्यम् इत्येवं जिज्ञासायां यदापि इति पक्षः आरब्धः। यदापि प्रपञ्चस्य सत्यत्वेन न अज्ञानकार्यत्वं, तत्र प्रपञ्चस्य सत्यत्वेन इत्यनेन वेदान्ते तु तावत् प्रपञ्चस्य मिथ्यात्वम् अङ्गीक्रियते। तद्वदत्र मिथ्यात्वं नास्ति, प्रपञ्चः सत्यभूतः एव अस्ति इत्येवम्। अतः प्रपञ्चस्य सत्यत्वेन अज्ञानकार्यत्वं, तत्र सविलास अज्ञानमिति पूर्वमुक्तं, तादृशप्रतीयमानप्रपञ्चः इति तत्सम्पादकम् अज्ञानमस्ति, तत् भासकम् अज्ञानमस्ति। तद्वदत्र नास्ति, न अज्ञानकार्यत्वम्, अज्ञानवशात् प्रपञ्चः भासते इति नास्ति, अपि तु प्रपञ्चः वस्तुतः अस्त्येव इति एकः अंशः। द्वितीयांशः मोक्षश्च एकविंशतिदुःखध्वंसादिरूपः तत्त्वज्ञानजन्यः। मोक्षश्च कीदृशः इति चेत् एकविंशतिदुःखध्वंसाः, तत्र ध्वंसः एकविंशतिसङ्ख्याकः, दुःखध्वंसः एकविंशतिसङ्ख्याकः। तत् षड् इन्द्रियाणि, षड् विषयाः, षट् ज्ञानानि, सुखं दुःखं शरीरम् इत्येवम् एकविंशति दुःखानि वर्तन्ते। तेषाम् एकविंशतिदुःखानाम् अपि ध्वंसः एव मोक्षः इत्येवं नैयायिकानां मतं। स च मोक्षः पुनः कीदृशः इति चेत् तत्त्वज्ञानजन्यः। तत्त्वज्ञानेन अयं मोक्षो जायते इत्येवं मतमपि प्रामाणिकम् इति नैयायिकमतं यदि आद्रियते तदा वेदातिरिक्तप्रमाणेन स्वातन्त्र्येण अबोध्यत्वे सति वेदबोध्यत्वमेव तत्त्वज्ञाननिष्ठ इष्टसाधनतायां वर्तते। यतोहि एतादृशदुःखध्वंसजनकत्वं प्रमाणान्तरेण न ज्ञातमस्ति इति कृत्वा पुनः तस्मिन् मते ब्रह्मज्ञाने ब्रह्मज्ञाने नाम तत्त्वज्ञाने धर्मलक्षणस्य अतिव्याप्तिरस्त्येव इत्येवम्। अतः उच्यते तदा मोक्षजनकत्वस्य प्रमाणान्तर अगम्यत्वात्, तादृश नैयायिकमते मतानुरोधेन चिन्तयामश्चेत् तदा मोक्षजनकत्वस्य प्रमाणान्तर अगम्यत्वात्, मोक्षजनकत्वं तत्त्वज्ञानस्य प्रमाणान्तरेण ज्ञातुं न शक्यते, मोक्षस्य स्वरूपमेव अन्यादृशं जातमस्ति इति कृत्वा अगम्यत्वात् तत्र धर्मत्वपरिहारार्थं वेदबोधितत्वं विहाय विधिबोधितत्वं देयम्। तत्र धर्मत्वपरिहारार्थं तादृशतत्त्वज्ञाने धर्मलक्षणस्य अतिव्याप्तेः परिहारार्थं वेदबोधितत्वम् इति यद्दलमस्ति तत्सर्वं त्यक्त्वा विधिबोधितत्वम् इति दीयते। विधिबोधिताय इष्टसाधनता तद्वत्वम्। ज्ञानस्य प्रमाणवस्तुपरतन्त्रत्वेन प्रवर्तनाविषयत्वाभावात् न विधिबोध्यत्वम्। कथं तत्र अतिव्याप्तिर्वारयितुं शक्यते विधिबोधितत्वे दत्ते इति उक्तं। ज्ञानम् अस्ति, इदानीं तत्त्वज्ञाने अतिव्याप्तिरुच्यमाना अस्ति। ज्ञानं विधिना विषयीक्रियमाणं न भवति इति। किमर्थं? प्रमाणवस्तुपरतन्त्रत्वेन प्रमाणीभूतं यद् किञ्चित् वस्तु, प्रमाणं यद् वर्तते, प्रमाणीभूतं यद् किञ्चित् अनुमानं प्रत्यक्षादिकं वा, तदनुरोधेन वस्तुपरतन्त्रमस्ति ज्ञानं। यथा वस्तु अस्ति तदनुरोधेन तत्र ज्ञानं भवति इति। अतः प्रमाणं यथा उपस्थापयति तदनुरोधेन ज्ञानं भवति। पुरुषतन्त्रत्वं नास्ति, पुरुषानुरोधेन नास्ति ज्ञानं, प्रमाणानुरोधेन तद्भवति इति वस्तुतन्त्रपरमस्ति। अतः वस्तुपरतन्त्रत्वं ज्ञानस्य अस्ति इति कृत्वा प्रवर्तनाविषयत्वाभावात् यदि पुरुषतन्त्रं स्यात् तर्हि तत्र प्रवर्तनया विषयीकर्तुं शक्यते। ज्ञानं तु वस्तुपरतन्त्रमस्ति, प्रमाणानुरोधेन वस्तुपरतन्त्रमस्ति इति कृत्वा प्रवर्तनया तद् विषयीकर्तुं न शक्यते इत्येवम्।
अतः प्रवर्तनाविषयत्वाभावात् न विधिबोध्यत्वं। ज्ञाने विधिबोध्यत्वं वक्तुं न शक्यते। तस्मात् तत्र अतिव्याप्तेः विधिबोध्यत्वं वक्तुं न शक्यते नाम विधिः ज्ञानं न विषयीकरोति। तस्मात् विधिबोधित इष्टसाधनत्वं ज्ञाने नास्ति इति कृत्वा तत्त्वज्ञानस्य तत्त्वज्ञाने धर्मलक्षणस्य या अतिव्याप्तिः प्रसक्ता सा एवं वारयितुं शक्यते इत्येवं अत्र मूलग्रन्थः अस्माभिर्दृष्टः। तस्य व्याख्यानम् इदानीम् अत्र प्रदर्श्यते। ननु तरति शोकम् आत्मवित् इत्यादि वाक्यजन्य शोकशब्दवाच्य अविद्यानिवृत्तिसाधने आत्मज्ञाने अग्निर्हिमस्य भेषजम् इति वेदवाक्यजन्य हिमनिवृत्तिजनके अग्नौ च त्वदुक्तधर्मलक्षणस्य अतिव्याप्तिः इत्याशङ्कां परिहर्तुमाह वेदबोध्यत्वञ्च। अत्र वेदबोध्यत्वञ्च इत्येवं पङ्क्तेः अवतरणिका उच्यते। वेदे तरति शोकमात्मवित् इति उपनिषदि दृश्यते। तरति शोकम् आत्मवित् कः अर्थः? आत्मवित् आत्मज्ञानी नाम यस्य ब्रह्मज्ञानमस्ति सः शोकं तरति इत्येवमर्थः। तर्हि आत्मज्ञानवतः शोकनाशः उक्तः अस्ति। तदनुरोधेन अत्र एवं निरूप्यते। अस्मिन् वाक्ये शोकशब्दस्य अज्ञानम् अविद्या इत्यर्थः। तरति इत्यनेन अविद्यायाः निवृत्तिर्भवति इत्येवम् अंशः ज्ञायते। तद् अत्र सः अंशः अत्र प्रतिपादितः। इत्यादि वाक्यजन्यशोकशब्दवाच्याया अविद्या तन्निवृत्तिः तरति इत्यनेन निवृत्तिः बुध्यते। अतः अविद्यानिवृत्तिः। किं तत्र साधनं? कः शोकं तरति? आत्मवित् शोकं तरति। तर्हि आत्मज्ञानं तत्र साधनम् इत्येवम् अंशः उन्नेतुं शक्यते इति कृत्वा अविद्यानिवृत्तिसाधने आत्मज्ञाने अतिव्याप्तिरस्ति। वेदबोधित इष्टसाधनत्वम् अस्ति इति कृत्वा। द्वितीयम् अग्निर्हिमस्य भेषजम् इति वेदवाक्यमस्ति। हिमस्य अग्निर्भेषजम्। हिमस्य नाशार्थम् अग्निः भेषजस्थाने अस्ति। यथा रोगनाशार्थम् औषधं भेषजस्थाने भवति तद्वत् हिमस्य वारणार्थम् अग्निः भेषजस्थाने अस्ति। एवं तेन किं वक्तुं शक्यते? हिमनिवृत्तिजनकः अग्निः इति वेदेन बोधितमस्ति। हिमनिवृत्तिः यस्य इष्टमस्ति तत् साधनत्वम् अग्नेः वेदबोधितमस्ति इति कृत्वा अग्नौ धर्मलक्षणस्य अतिव्याप्तिर्भवति इति। अतः वेदवाक्यजन्य हिमनिवृत्तिजनके अग्नौ च वेदवाक्यजन्य इत्यस्य वेदवाक्यबोध्य इत्यर्थः तत्र वस्तुतः उचितः अस्ति। वेदवाक्यबोध्य इत्येवम् अर्थग्रहणमुचितम्। च त्वदुक्तधर्मलक्षणस्य अतिव्याप्तिः वेदबोधित इष्टसाधनत्वम् इति यत् पूर्वोक्तं धर्मलक्षणं तस्य अत्र आत्मज्ञाने अतिव्याप्तिः अग्नौ च अतिव्याप्तिरस्ति इति या आशङ्का तस्याः परिहारार्थं वेदबोध्यत्वं च इत्येवं पङ्क्तिरारब्धा। वेदातिरिक्तप्रमाणेन इत्येवं वेदातिरिक्तप्रमाणेन स्वातन्त्र्येण अबोध्यत्वम् इत्याद्यस्ति। तत्र वेदातिरिक्तप्रमाणेन इति एवञ्च वेदजन्य अज्ञातज्ञानरूप अबाधितप्रतीतिविषयत्वं तत्त्वम् इति फलति। वेदबोध्यत्वस्य कः परिष्कारः सञ्जातः? स्वातन्त्र्येण अबोध्यत्वे सति वेदातिरिक्तप्रमाणेन स्वातन्त्र्येण अबोध्यत्वे सति वेदबोध्यत्वम् इत्येवं परिष्कारः उक्तः। तस्यापि कः अर्थः इत्येवम् उच्यते। पर्यवसानं को भवति इत्यंशः उच्यते। वेदजन्य अज्ञातज्ञानरूप अबाधिताया प्रतीतिः वेदवाक्यजन्या काचन प्रतीतिः सा च कीदृशी अस्ति? अज्ञातज्ञानरूपा। तद्विषयः पूर्वं प्रमाणान्तरेण न ज्ञातः तादृशः प्रमाणान्तरेण बाधोऽपि तस्य अर्थस्य नास्ति विज्ञानस्य च नास्ति। अतः अज्ञातज्ञानरूपा प्रतीतिः अबाधिता च सा प्रतीतिः या वेदवाक्यजन्या अज्ञातज्ञानरूपा अबाधिता या प्रतीतिः तद्विषयत्वमेव वेदबोध्यत्वम्
इत्येवं तत्त्वं तद्विषयत्वं तत्त्वं नाम वेदबोध्यत्वम् इत्ययम् अंशः फलति। नाम स्वातन्त्र्येण अबोध्यत्वम् इत्यादि यदुक्तं तस्यैव एवं परिष्कारः सम्भवति इति अभिप्रायः निरूपितः। इदानीम् अत्र वयं ज्ञातुं अत्र अतिव्याप्तेः वारणम् एतत् परिष्कारानुरोधेनापि ज्ञातुं शक्नुमः। आत्मज्ञाने तत्र अतिव्याप्तिरुक्ता आसीत्। तत्र अतिव्याप्तिः कथं वार्यते? सामान्यमुखे यत् यद्विषयक यद्विषयक अज्ञानं तद्विषयकज्ञानेन निवर्तते इत्येवं सामान्यमुख्यव्याप्तिः पूर्वं प्रदर्शिता। तर्हि वेदजन्य अज्ञातज्ञानरूपप्रतीतिविषयत्वम् आत्मज्ञानस्य नास्ति। यतोहि सामान्यमुख्यव्याप्त्यैव अयमंशः इति ज्ञायते, अज्ञातज्ञानरूपत्वं प्रतीतेः गतम्। यद्यपि वेदजन्या प्रतीतिः अबाधिता च सा प्रतीतिरस्ति, परन्तु तत्र अज्ञातज्ञानरूपत्वं नास्ति प्रमाणान्तरेण ज्ञातत्वात् इत्येवम्। अतः एतादृश इष्टसाधनत्वम् आदाय तादृश आत्मज्ञाने अतिव्याप्तिर्वक्तुं न शक्यते। इष्टसाधनत्वे वेदजन्य अज्ञातज्ञानरूप अबाधितप्रतीतिविषयत्वं नास्ति, एतादृशवेदबोध्यत्वं नास्ति इति कृत्वा वारणं कर्तुं शक्यते इति। अग्नौ अपि अतिव्याप्तेः वारणं कर्तुं शक्यते। किमर्थं? हिमस्य अग्निः वारकमित्ययमंशः अपि अन्वयव्यतिरेकाभ्यां सिद्धः। तर्हि वेदजन्य अज्ञातज्ञानरूपप्रतीतिः इयं प्रतीतिर्न भवति। अग्निर्हिमस्य भेषजमित्यनेन जायमाना या प्रतीतिः सा अज्ञातज्ञानरूपा नास्ति इति कृत्वा तद्बोधित यद्यपि अत्र इष्टसाधनत्वं बोधितं स्यात्, तथापि अज्ञातज्ञानरूपप्रतीतिविषयत्वम् इष्टसाधनत्वे नास्ति इति कृत्वा अत्र अग्नोऽपि अतिव्याप्तेः वारणं कर्तुं शक्यते इत्येवम्। अत्र ज्ञाने प्रतीतौ अबाधितत्वमिति विशेषणं दत्तं। तत् किमर्थम् इत्युच्यते, आपातप्रतिपन्न इष्टानिष्टसाधनत्वस्यापि वेदबोधितत्वात् तत्र अतिव्याप्तिवारणाय अबाधितेति। आपातप्रतिपन्न इष्टानिष्टसाधनत्वस्यापि वेदबोधितत्वात्। तत्र सामान्यतः एवं तत्र तृप्त एव एनम् इन्द्रः प्रजया पशुभिश्च एतत् करोति इत्येवम् अर्थवादादिषु देवताफलं यच्छति इत्ययम् अंशः निरूपितः भवति। देवता फलं यच्छति, इन्द्रः तृप्तः सन् प्रजया पशुभिश्च यजमानं तर्पयति, यजमानस्य कृते प्रजापश्वादि फलं यच्छति इत्येवं फलदानकर्तृत्वं देवतायाः अर्थवादेषु प्रतिपादितमस्ति। अतः तदुक्तम् आपातप्रतिपन्न इष्टसाधनत्वं वेदबोधित इष्टसाधनत्वं तत्र को वर्तते? इदञ्च अज्ञाततया ज्ञायमानमस्ति। अतः एवं वेदजन्य तादृशवेदशब्देन तादृशः अर्थवादः ग्राह्यः। तृप्त एव एनमिन्द्रः प्रजया पशुभिश्च तर्पयति इत्यर्थवादः ग्राह्यः। तादृशवेदजन्य अज्ञातज्ञानरूपा प्रतीतिरेव तादृशी प्रतीतिः, देवताफलं यच्छति इति प्रतीतिः, तद्विषयत्वम् इष्टसाधनतायामस्ति इति कृत्वा, आपातप्रतिपन्न इष्टसाधनतायामस्ति इति कृत्वा देवताया इदानीम् अन्यत्र अतिप्रसक्तिः भवति इत्येवम्। अतस्तद्वारणार्थम् अबाधितत्वमिति प्रतीतो विशेषणं दत्तं। तादृशी प्रतीतिः बाधिता एव अस्ति। फलजनकत्वेन देवतायाः धर्मत्वं यदस्ति, फलजनकत्वेन धर्मत्वम्, अन्यथा देवतायाः धर्मत्वमिष्यते, उद्देशाङ्गत्वेन देवतायाः धर्मत्वमिष्यते, फलजनकत्वेन देवतायाः धर्मत्वप्रतीतिः या अस्ति सा अत्र वारिता भवति इत्येवम्। अथवा अन्यत् किञ्चित् फलजनकत्वं सामान्यतः अर्थवादेन तत्र इतस्ततः निरूपितं भवति। यथा इतस्ततः इत्यस्य यस्य पर्णमयी जुहुर्भवति न स पापं श्लोकं शृणोति इत्यत्र जिह्वाः अङ्गत्वमिष्यते। तत्र
अतः धर्मत्वम् इष्यते, परन्तु पर्णतायाः अपि धर्मत्वम् इष्यते, परन्तु पापश्लोक अश्रवणं नाम अपकीर्ति अश्रवणरूपफलजनकत्वेन यद्धर्मत्वं तन्नास्ति, तद् बाधितमस्ति इति तादृशप्रतीतेः वारणार्थम् अबाधितत्वमिति प्रतीतो विशेषणं देयम् इत्येवं। ब्रह्मविषयकेति तद्विषयककार्य अज्ञाननिवृत्तिरूपे इत्यर्थः। तत्र ब्रह्मविषयकसविलास अज्ञानमित्यस्ति, अतः तद्विषयककार्य अज्ञाननिवृत्तिरूप इत्येवं। ब्रह्मविषयक कार्य अज्ञानं कार्यभूत तादृशकार्यादि सम्बन्धि यदज्ञानमस्ति तस्य निवृत्तिरूपात्। प्रमाणान्तरेति प्रत्यक्षप्रमाणसिद्धस्य इत्यर्थः। तत्र प्रमाणान्तरसिद्धस्य अज्ञानस्य निवृत्तिः ज्ञानेन भवति इति तु प्रत्यक्षेण प्रमाणेन एव अवधारितमस्ति इति। मया तु पूर्वं सामान्यमुखी व्याप्तिरुक्ता, इदानीं प्रत्यक्षप्रमाणेनैव अयमंशः अवधारितः। तत् अनन्तरम् उपनिषद्बोध्यत्वेपि इत्यस्ति। तत्र उपनिषद् इति तरति शोकमात्मवित् अग्निर्हिमस्य भेषजम् इत्याद्युपनिषदादिबोध्यत्वेपि इत्यर्थः। उपनिषत्पदेन किं ग्राह्यं, कीदृशं वाक्यं ग्राह्यम् इत्यंशः निरूपितः। तरति शोकमात्मवित् इति उपनिषत्, अग्निर्हिमस्य भेषजम् इत्याद्युपनिषद्बोध्यत्वमस्ति इत्येवं। तस्य न तस्य धर्मत्वापत्तिः इति तस्य शब्देन आत्मज्ञान अग्न्यादेः ग्रहणम्। आत्मज्ञान अग्न्यादेः धर्मत्वं वारयितुं शक्यते इत्येवं रीत्या। इत्येवं वेदबोध्यत्वस्य परिष्कारं कृत्वा ब्रह्मज्ञानस्य अग्नेश्च अतिव्याप्तिर्या आसीत् सा वारयितुं शक्यते इत्ययमंशः अत्र व्याख्याने दृष्टः अस्ति। अग्रिमस्य यद्व्याख्यानं यदापि प्रपञ्चस्य सत्यत्वेन इत्यस्य व्याख्यानं नैयायिकमतानुरोधेन मोक्षस्य स्वरूपं स्वीकृत्य यद्व्याख्यानं क्रियते तद् अग्रिमकक्षायां भवतु। नमस्कारः।